ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे भवामः। अस्य प्रकरणस्य तत्र अस्माकं क्रमे 64तमः पाठः गतपाठः प्रवृत्तः। तस्मिन् प्रकरणे अस्माभिः निपात एका जनाङ् इति सूत्रम् आदाय विस्तरेण चर्चा कृता। तत्र एकः अच् निपातः आङ्वर्जः प्रगृह्य संज्ञकः भवति इति तस्य सूत्रस्य अर्थः अस्माभिः पठितः। तत्र इ विस्मये उ वितर्के इति अर्थं पठित्वा तदनन्तरं इ इन्द्रः उ उमेशः इति तत्र उदाहरणानि दृष्टानि। तदनन्तरं सिद्धान्तः ज्ञातः, नाम तत्र अनाङ्गिति निषेधः कृतः वर्तते इति कारणात् यः ङित् नास्ति आ तस्य तु प्रगृह्यसंज्ञा भवत्येव। यथा आ एवं नु मन्यसे, आ एवं किल तत्। परन्तु ङित् यः भवति आङ् इत्यस्मात् लब्धः आ तस्य तु प्रगृह्यसंज्ञा न भवति। अतः ईशदूषणार्थे यः प्रयुक्तः आ इति सः तु प्रगृह्यसंज्ञायाः अभावात् सन्धिकार्यं लभते एव। अतः आ उष्णम् ओष्णम् इति रूपं भवत्येव। एतावत् पठित्वा ततः अस्माभिः कश्चन नियमः ज्ञातः यत् अयम् आङ् यः आरूपेण श्रूयते अथवा अपरः च यः आ, तत्र अस्माभिः कथं ज्ञातव्यं यत् अत्र ङित् आवर्तते अथवा अमुके स्थले अङित् आवर्तते। तदर्थं भाष्यस्य कारिका ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोरङित् इति भाष्यस्य काचित् कारिका तत्र अस्माभिः पठिता। तस्याः कारिकायाः समन्वयनम् अस्माभिः कृतम्। ज्ञातं च वाक्यस्मरणयोः एषः आ ङित् भवति, तद्भिन्नार्थे नैव वाक्यस्मरणयोः एषः आ अङित् भवति, तद्भिन्नार्थे एषः ङिदेव भवति ईषदादिषु अर्थेषु। अयं कश्चन विषयः अस्माभिः तत्र पठितः। ततः अस्मिन् सूत्रे प्रयुक्तं यत्पदम् एकाच् इति तत्र कर्मधारयः एव आश्रयणीयः। बहुव्रीहिस्तु आश्रयितुं न शक्यते। बहुव्रीहेः आश्रयणं यदि क्रियेत तर्हि प्रेदम् इत्यादिषु अपि प्र इत्यादीनां निपातानां प्रगृह्यसंज्ञा स्यात्। तेन प्रेदम् इत्यादिषु प्रयोगेषु गुणः न स्यात्। अतः तत्र कर्मधारयः एव आश्रीयते, बहुव्रीहिस्तु नैव आश्रीयते इति अस्माभिः कश्चन विशिष्टः सिद्धान्तः अपि तत्र ज्ञातः। समीचीनम्। एतावान् विषयः अस्माभिः गतपाठे पठितः। सम्यक्। एवञ्च अयम् आसीत् 64तमः पाठः अस्माकं क्रमे। व्याख्यायाञ्च अन्तिमा पङ्क्तिः गतपाठे इत्थं पठिता।
नाम गतपाठस्य अन्तिमा पङ्क्तिः व्याख्यायाः इत्थं पठिता। एकः अच् यस्य इति बहुव्रीहिस्तुनाश्रितः तथा सति प्रेदम् इत्यादौ अतिप्रसङ्गात् इति। इतः अग्रे अस्माभिः अधुना पठनीयं वर्तते। एवञ्च पञ्चषष्टितमस्य पाठस्य अथवा पञ्चषष्टस्य पाठस्य अधुना भवति आरम्भः। सम्यक्। तत्र अस्मिन् पाठे वयम् अग्रिमं सूत्रं पठामः। तत्सूत्रम् एवं भवति ओत् इति। सम्यक्। ओत् इत्यस्मिन् सूत्रे एकमेव पदं भवति। इदं च पदं तकारान्तं प्रथमाविभक्तेः एकवचनान्तं च भवति। अस्मिन् सूत्रे एतत् सूत्रं प्रति किं किम् अनुवर्तते तत् कथयति व्याख्याता। निपात इत्यनुवर्तते। नाम साक्षात् गतसूत्रं यद् वर्तते निपात एका जनाङ्, तस्मात् सूत्रात् निपातः इत्यस्य अनुवर्तनं भवति। कथयति ओदिति तस्य विशेषणं। निपातः इति आयाति तद्विशेष्यपदं भवति यद् अनुवृत्त्या लभ्यते। प्रकृते ओत् इति यद् पठितं तद् तस्य विशेषणं भवति। अतः तदन्तविधिः भवन्तः जानन्ति एव। तत्र येन विधिस्तदन्तस्य विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य। अतः अत्र ओत् इति विशेषणं निपातस्य बोधकं भवति, स्वस्य चापि रूपस्य बोधकं भवति। यस्य अन्ते तिष्ठति तस्य बोधकं भवति। अग्रे कथयति प्रगृह्यम् इत्यनुवर्तते। प्रगृह्यम् इत्यस्य अनुवृत्तिः भवति। कथयति पुल्लिङ्गतया च विपरिणम्यते। नाम पुल्लिङ्गे तस्य विपरिणामः परिवर्तनं भवति इत्यर्थः। कुतः? यतः निपातः तत्र पुल्लिङ्गे अस्ति अधः। तदा ओदन्त इत्यादिना सूत्रार्थं पश्यन्तु। ओदन्तः निपातः प्रगृह्यः स्यात्। नाम ओकारान्तः यः निपातः वर्तते तस्य प्रगृह्यसंज्ञा भवति इत्यर्थः। एवं खलु निपाताः के क्व पठिताः इति वयं जानीमः। प्राग्रीश्वरान् निपाताः इति। तेषु एव क्वचित् चादिषु वा अन्यत्र वा ओकारान्ताः निपाताः अपि पठिताः। यथा अहो, ओ, आहो, उताहो, हो, अथो एतादृशाः बहवः ओकारान्ताः निपाताः अपि सन्ति। तर्हि यः कोऽपि ओदन्तः निपातः अस्ति सः प्रगृह्यसंज्ञां लभते। तस्य प्रगृह्यसंज्ञा भवति ओत् इत्यनेन सूत्रेण इति अर्थः सूत्रस्य। उदाह्रियते अहो ईशाः। तत्र अहो इति अस्ति खलु, तस्य निपातसंज्ञा अस्ति। सः निपातः। सः ओकारान्तः अपि अस्ति। यतः ओत् इत्यत्र तपरकरणं कृतं खलु, अतः ओ इति समकालस्य एव संज्ञा भविष्यति। कश्चन औकारान्तः निपातः अस्ति यदि, तर्हि तस्य ग्रहणम् अत्र न भविष्यति। कुतः? तपरकरणसामर्थ्यात्।
एवं खलु। अतः अहो ईशाः इत्यत्र यः ओदन्तः निपातः अस्ति अहो इति, तस्य प्रगृह्यसंज्ञा ओत् इत्यनेन सूत्रेण। प्रगृह्यसंज्ञायाम् ईशा इति पदस्य यः अच् वर्तते ई, तस्मिन् परतः प्रकृतिभावः भवति प्लुतप्रगृह्य अचिनित्यम् इत्यनेन सूत्रेण। सम्यक्। अतः अहो ईशा इत्यत्र समासः न भवति, क्षन्तव्यः, सन्धिकार्यं न भवति। अन्यथा ओ स्थाने अवादेशः भवति स्म। अहवीशाः इति अनिष्टः प्रयोगः लभ्यते स्म। सम्यक्। कथयति व्याख्याता, अनेकाच्त्वात् पूर्वसूत्रेण अप्राप्तौ वचनम्। निपातः एव अस्ति कः, अहो इति, परन्तु एकाच् नास्ति, एकश्चासौ अच्च। कर्मधारयपक्षे अपि एकाच् नास्ति, बहुव्रीहिपक्षे अपि एकाच् नास्ति। यद्यपि तत्र बहुव्रीहिः न स्वीक्रियते इति अस्माभिः सिद्धान्तः पठितः एव। अतः निपात एकाजनाङ् इत्यनेन प्रकृते प्रगृह्यसंज्ञा न प्राप्नोति इत्यतः अस्य सूत्रस्य आरम्भः अत्र कृतः। सम्यक्। ततः परम् अग्रिमं सूत्रं पठनीयमस्ति। अस्मिन् सूत्रे तु इमानि एव उदाहरणानि अत्र सन्ति। अहो इति निपातः आश्चर्यादिषु अर्थेषु उपयुज्यते। तत्र वृत्तिकारेण अन्यानि अपि उदाहरणानि दत्तानि। आहो इति, उदाहो इति। एकः निपातः अस्ति नो इति। नो इदानीं, नयः अथवा न इत्यस्य यः अर्थः भवति खलु, निषेधः, तस्मिन् अर्थे ओकारान्तः अपि निपातः अस्ति नो इति। यथा मया न खादनीयम् इति वयं मया नो खादनीयम् इत्यपि वक्तुं शक्नुमः। अतः सः ओकारान्तः निपातः, अतः नो इति। अपि च अहो अधुना, एतादृशानि उदाहरणानि वृत्तिकारेण अपि दत्तानि सन्ति। प्रकृते तु एकमेव उदाहरणं दत्तम्। अन्यानि उदाहरणानि अस्माभिः तत्र तत्र द्रष्टव्यानि। निपातप्रकरणम् अन्वेष्टव्यं। तत्र निपाताः सङ्कलनीयाः, के ओकारान्ताः सन्ति, तेषाम् अर्थः ज्ञातव्याः, ते निपाताः व्यवहारे अपि आनेयाः। तत्र तत्र प्रगृह्यसंज्ञायाः प्रकृतिभावस्य च विषये अपि अवधानं कर्तव्यम्। एतावान् एव विशेषः ओत् इत्यस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रम् एवं भवति। सम्बुद्धौ शाकल्यस्येतावनार्षे इति। सूत्रस्य पदपरिचयः प्राप्तव्यः। सम्बुद्धौ सप्तमी विभक्तेः एकवचनम् अस्ति। द्वितीयं पदं शाकल्यस्य इति षष्ठी विभक्तेः एकवचनम् अस्ति। तृतीयं पदम् इतौ इति सप्तमी विभक्तेः एकवचनम् अस्ति। अनार्षे इति सप्तमी विभक्तेः एकवचनम् अस्ति। सम्यक्। अनार्षे अस्य कथं विग्रहः? न आर्षः, अनार्षः।
आर्षानार्षयोः च भेदः अस्माभिः पूर्वमपि स्फुटः जातः। आर्षः वैदिकः, अनार्षः अवैदिकः, अथवा आर्षः वेदः, अनार्षः अवेदः। सम्यक्। तत्र नञ् तत्पुरुषसमासः भवति। क्व अनार्षे इत्यत्र किं किम् अनुवर्तते तद् द्रष्टव्यम्। तत्र ओत् इत्यस्मात् सूत्रात् ओत् इति अनुवर्तते। प्लुतपरगृह्य नैव किं तद् ईदुदेद्विवचनं प्रगृह्यम् इत्यस्मात् प्रगृह्यम् इति च अनुवर्तते। अन्यः अर्थः सूत्रात् एव लप्स्यते। व्याख्याता किं कथयति तत् एकवारं पश्यामः। कथयति सम्बुद्धौ इति निमित्तसप्तमी ओत् इति अनुवृत्तेन अन्वेति। सूत्रे सम्बुद्धौ इति अस्ति खलु, तत्र निमित्तसप्तमी अस्ति, नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति विषयः तत्र अन्तर्भवति। परन्तु सम्बुद्धि इति शब्दः परतः नापेक्षितः। परन्तु अस्य सम्बुद्धौ इत्यस्य पदस्य अन्वयः क्व अर्थात् सम्बन्धः क्व इति चेत् ओत् इत्यत्र। नाम सम्बुद्धिनिमित्तकः यः ओकारः, यः ओत् इति अर्थः लप्स्यते, स च अर्थः कदा लप्स्यते? यदा सम्बुद्धौ इत्यस्मिन् पदे अनुवृत्ते ओत् इत्यस्मिंश्च पदे मिथः अन्वयः भविष्यति, तदा अयमर्थः लप्स्यते। अग्रे कथयति प्रगृह्यम् इत्यनुवर्तते। तद् उक्तमेव अस्माभिः। पुल्लिङ्गतया च विपरिणम्यते। पुनः पुनः वदन्नस्ति, पश्यन्तु सर्वेषु सूत्रेषु एतद्वाक्यम् उक्त्वा, नाम एतद्वाक्यं पुनः पुनः उक्त्वा इदमेव कथयितुं तत्र इच्छति एषः व्याख्याता, यत् अनुवृत्तिपदानि पूर्वं कस्मिंश्चित् अपि लिङ्गे यदि भवन्ति तानि अपेक्षानुसारं कदाचित् लिङ्गविपरिणाममपि प्राप्नुवन्ति, न केवलं विभक्तिविपरिणाममेव व्याख्यानात्। अस्तु, इदानीम् आर्षशब्दस्य विषये कथयति। पूर्वं सामान्येन श्रुतम्, अत्र तु तस्य व्युत्पत्तिमेव कथयन् अस्ति। ऋषिर्वेदः, ऋषिः नाम वेदः। तदुक्तं ऋषिणा इत्यादौ तथा दर्शनात्। तदुक्तं ऋषिणा इति भाष्यादौ अथवा स्मृत्युषु अथवा वाङ्मये तथा प्रयोगः दृश्यते। तदुक्तं ऋषिणा इति। ऋषिः नाम वेदः। तत्र ऋषिवेदयोः अभेदात् इदमुच्यते। कुतः? यतः वेदः अस्माकं ऋषीणाम् अन्तःकरणे प्रकाशितः भवति, अथवा ईश्वरेण अन्तःकरणे वेदज्ञानस्य प्रकाशनं क्रियते। ततः परं श्रुतिपरम्परया सः अर्थः अथवा वेदवाक्यानि अथवा वैदिकं ज्ञानम् अस्मान् यावत् प्राप्तं भवति। अतः तत्र उच्यते ऋषिः अर्थात् वेदः। कुतः एवं क्रियते? तदुक्तं ऋषिणा, अर्थात् वेदवाक्यं क्वचित् यदि दृश्यते अथवा वेदवाक्यात् किमपि उद्धरणम् अस्माभिः स्वीकर्तव्यं भवति, तर्हि तत्र वयं कथयामः तदुक्तं ऋषिणा इति। यद्यपि मूलतः ऋषिवचनं तन्न भवति, तत्तु ईश्वरवचनं भवति, परन्तु ऋषिकारणात् तद्वचनं
श्रुतिपरम्परया अस्माकं सविधे लब्धं भवति, अतः वयं कथयामः तदुक्तं ऋषिणा इति। इत्यादौ तथा दर्शनात्, नाम शिष्टैः एवं रीत्या उच्यते, तदुक्तं ऋषिणा। अतः ऋषिः अर्थात् वेदः इत्यर्थः तत्र ग्राह्यः। अन्यामपि व्युत्पत्तिं ऋषिशब्दस्यापि वयं ज्ञातुं शक्नुमः प्रकारान्तरेण। तत्र उच्यते ऋषति, ऋषधातुः तत्र प्राप्त्यर्थे अपि उपयुज्यते। ऋषति अर्थात् प्राप्नोति, किं सर्वान् मन्त्रान् ज्ञानेन, अथवा ज्ञानेन पश्यति सर्वान् मन्त्रान् यः सः ऋषिः। एवं खलु ज्ञानसंसारयोः पारगन्ता इत्यपि कथयति कोशकारः। शास्त्रकृताचार्यः नाम शास्त्रं येन कृतं भवति तादृशः आचार्यः अपि ऋषिः भवति, यथा पाणिनिः, पतञ्जलिः, कात्यायनः इत्यादयः। वेदस्यापि नामान्तरं भवति, तत् कथं भवति तत् व्याख्यात्रा उक्तम्। अग्रे उच्यते ऋषौ भवः आर्षः, अर्थात् वेदे भवः आर्षः भवति। ऋषिशब्दात् तत्र भवः इत्यस्मिन् अर्थे अण् इति प्रत्ययः क्रियते। ऋषि अण् आदिवृद्धिः, अर्थात् ऋ स्थाने आर् इति वृद्धिः भवति। आर् षि अ, आर्षि अ इत्यवस्थायां यस्येति चैत्यनेन सूत्रेण आर्षि इत्यत्र विद्यमानस्य इकारस्य लोपः भवति। आर्ष अ, आर्ष सुप्रत्ययः सस्य ऋत्वे विसर्गे सति आर्षः इति रूपं सिद्ध्यति। सम्यक्। अग्रे उच्यते न आर्षः अनार्षः। ततः कथयति अवैदिके इति शब्दे परतः इत्यर्थः। एवं खलु सूत्रे उक्तं खलु सम्बुद्धौ शाकल्यस्य इतौ अनार्षे, अर्थात् अनार्षे इतौ, तत्र इतौ इति सप्तमी या प्रयुक्ता सा सप्तमी इति अव्ययस्य प्रकृतेः अनुकरणं विधाय उक्ता वर्तते। यद्यपि व्यवहारकाले इति शब्दस्य सर्वत्र समानं रूपं भवति। इति शब्दस्य सप्तमी कदापि इतौ इति न व्यवह्रियते, इति इत्येव। कुतः अव्ययं तत्? सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम् इति लक्षणम् अव्ययस्य। अतः सूत्रे अर्थनिर्देशाय अथवा विधानकरणाय अथवा शब्दानुशासनाय अत्र तस्य प्रकृतेः अनुकरणं विधाय तथा इतौ इति इत्यादयः प्रयोगः, नाम अव्ययेभ्यः अपि विभक्तेः श्रवणं भवति। अदसोमात् इत्यत्र यथा अस्माभिः ज्ञातं, यद्यपि अदसः इति तत्र नाव्ययं, परन्तु अदस् इति शब्दस्य प्रकृतेः अनुकरणं कृत्वा अदसः इत्युक्तं। यद्यपि अदसः इति रूपं कदापि न भवति व्यवहारकाले प्रयोगे। सम्यक्। अयं सः एव अनार्षः इति शब्दः प्रयुज्यमानः अस्ति, यः तत्र अस्माभिः पूर्वम् अप्लुतवदुपस्थिते इत्यत्रापि चर्चितः अनार्षः इति शब्दः। स एव शब्दान्तरैः अत्र उक्तः तावदेव। अग्रे कथयति शाकल्यग्रहणाद् विकल्पः। तत्र शाकल्यस्य मते एषा व्यवस्था भवति, शाकल्याचार्यस्य मते। अन्येषां मते तु न भवति इति कृत्वा अस्माभिः उभयोः अपि आचार्योः मतम् अत्र ग्राह्यम्। अतः अस्मभ्यम् अत्र विकल्पः उपस्थितः भवति इति। सम्यक्। अग्रे कथयति तदाह सम्बुद्धिनिमित्तत्वात्
तक इत्यादिना नाम सूत्रार्थं कथयति। किं कथयति? मूले द्रष्टव्यं। सम्बुद्धिनिमित्तकः ओकारः वा प्रगृह्यः नाम तस्य विकल्पेन प्रगृह्य संज्ञा भवति। कदा? अवैदिके इतौ परे नाम अवैदिकः इति शब्दः यदा परतः भवति तदा। समीचीनम्। उदाह्रियते विष्णो इति सम्यक्। अपि च विष्ण इति द्वितीयम् उदाहरणं। तृतीयम् उदाहरणं विष्णविति इति। तर्हि स्थितिः स्थाप्यते। का स्थितिः? विष्णो इति। तत्र अत्र विद्यमानः यः ओकारः वर्तते, अपि च एतदपि अत्र अवधानम् इदमपि कर्तव्यं यत् प्रकृतसूत्रं प्रति निपात इति नानुवर्तते। इदानीं निपातविषयः समाप्तः। अधुना उच्यते सम्बुद्धिनिमित्तकः यः ओकारः, सम्बुद्धौ यः ओकारः श्रूयते सः इत्यर्थः। विष्णुशब्दः किमन्तः? उकारान्तः। तस्य सम्बोधने किं रूपं भवति? विष्णो। उ इत्यस्य गुणः भवति ओ इति। अतः तदुदाहरणमत्र शक्यं स्वीकर्तुम्। अतः विष्णो इति तत्र परतः इति शब्दः अपि प्रयुक्तः। स च इति शब्दः अवैदिकः। सम्यक्। कथयति व्याख्याता। अत्र ओकारः ह्रस्वस्य गुणः इति सम्बुद्धिनिमित्तकः क्व विष्णो इति इत्यत्र इति उक्तमेव। नाम सम्बोधने तस्य उकारस्य ओ इति आदेशः भवति अथवा गुणः भवति, गुणाख्यः आदेशः भवति। केन? ह्रस्वस्य गुणः। तच्च सूत्रं शब्दाधिकारप्रकरणे पठिष्यते। कथयति अत्र ओदन्तत्वे अपि निपातत्व अभावात् अप्राप्ते विभाषा इयम्। अप्राप्तविभाषा अस्ति एषा। ओदन्तत्वम् अस्ति, तथापि ओत् इति प्राक्तनसूत्रेण प्रगृह्यसंज्ञा कर्तुं न शक्यते। कुतः? यतः विष्णो इति सम्बोधने विद्यमानं रूपं निपातः नास्ति। अतः ओत् इत्यनेन सत्यपि ओदन्तत्वे विष्णो इत्यस्य प्रगृह्यसंज्ञा वक्तुं नैव शक्यते। ततः किं कर्तव्यं? सूत्रम् आरब्धव्यम्। आरब्धं च सूत्रकारेण सम्बुद्धौ शाकल्यस्य तावनार्षे इति। अतः एतेन सूत्रेण अप्राप्ता प्रगृह्यसंज्ञा विकल्प्यते। अतः अप्राप्तविभाषा एषा भवति। समीचीनम्। इति शाकल्यस्य मते इयं प्रगृह्यसंज्ञा। प्रगृह्यसंज्ञापक्षे प्रकृते तत्र प्लुतप्रगृह्य अचिनित्यम् इति सूत्रस्य उपस्थित्या प्रकृतिभावः अपि भवति, सन्धिकार्यं न भवति। विकल्पेन खलु प्रगृह्यसंज्ञा। अतः पक्षे सन्धिकार्यमपि भवति। तदेव कथयति व्याख्याता विष्णविति प्रगृह्यत्वाभावे रूपम् इति। यद्यपि अग्रिमं रूपं किं दत्तं? विष्ण इति। ततः अपि पूर्वं विष्णो इति इत्यवस्थायाम् अवादेशः भवति खलु प्रगृह्यसंज्ञायाः अभावपक्षे। अतः विष्णव इति
इत्यवस्थायां पुनः शाकल्यमते विद्यमानः एव लोपः अत्र प्रवर्तते। तत्र विकल्पेन ओकारान्तस्य सम्बुद्धिनिमित्तकस्य प्रगृह्यसंज्ञा अवैदिके इति शब्दे परतः अपि शाकल्यमते एव पुनः पक्षे यः अवादेशानन्तरं यः वकारः लब्धः तस्य विकल्पेन लोपः अपि शाकल्यमते एव। अतः विष्णव इति इत्यवस्थायां लोपः शाकल्यस्य इत्यनेन सूत्रेण विष्णव इत्यत्र विद्यमानस्य वकारस्य लोपः भवति। सोऽपि विकल्पेन, अतः विकल्पपक्षे विष्ण इति रूपं लभ्यते। शाकल्यस्य नाम अन्येषां मते लोपः न भवति यस्मिन् पक्षे तत्र विष्णविति इति रूपं लभ्यते। एवञ्च आहत्य त्रीणि रूपाणि अत्र उपलब्धानि भवन्ति। विष्णो इति एकं, विष्ण इति द्वितीयं, विष्णविति इति च तृतीयम्। विष्ण इत्यवस्थायां गुणविधानात् परं विष्णेति इति रूपं तु न भवति, अर्थात् गुणविधानमेव न भवति। कुतः? पूर्वत्रासिद्धं गुणदृष्ट्या लोपशाकल्यस्य इति त्रिपादिस्थस्य वलोपविधायकस्य सूत्रस्य असिद्धत्वात्। सम्यक् इति इमानि उदाहरणानि। प्रत्युदाहरणं मूले दत्तं, तच्चर्चनीयम्। किं कथयति पश्यन्तु। अनार्षे इति किम् इति पृच्छति। नाम अनार्षः अर्थात् अवैदिक इति शब्दः यदा परतः भवति तदैव एषा व्यवस्था प्रकृतिभावयुक्ता। यदि तु वैदिकः इति शब्दः परतः वर्तते तदा न, तदा तु प्रगृह्यसंज्ञा न, तदा तु गुणः भविष्यत्येव इति तत्र उदाहरति, प्रत्युदाहरति। किं पश्यन्तु। ब्रह्मबन्धवित्यब्रवीत्। वेदे क्वचिदिदं वचनं। तत्र ब्रह्मबन्धो इति अब्रवीत् एवं कश्चन प्रसङ्गः। तत्र एतद्वचनस्य वैदिकत्वात् अथवा आर्षत्वात् अस्मिन् वाक्ये यत् इति पदं तस्यापि वैदिकत्वम् अथवा तस्यापि आर्षत्वम्। अतः आर्षे इति शब्दे परतः तु उक्तः सम्बुद्धौ शाकल्यस्येतावनार्षे इति विधिः नैव प्रवर्तते। अतः तत्र रूपं भवति, नाम तत्र गुणसन्धिः भवत्येव। ब्रह्मबन्धो तस्य अवादेशः इति अविति, ब्रह्मबन्धवित् इति ब्रह्मबन्धविति। पुनः अब्रवीत् इति यत् लुङ्लकारस्य अग्रे क्रियापदम् अस्ति तेन सह अपि यण् भवति अग्रे। ब्रह्मबन्धवित्यब्रवीत् इति तत्र प्रयोगः सिद्ध्यति। अतः परतः इति शब्दः आर्षः वर्तते वा अनार्षः वर्तते वा इति विवेकः नितान्तम् आवश्यकः इति एतावान् विशेषः तत्र सम्बुद्धौ शाकल्यस्य तावनार्षे इति सूत्रस्थः। इदानीं वयम् अग्रिमं सूत्रं पठामः।
अग्रिमं सूत्रं भवति एवम् उयः इति। यद्यपि भाष्ये एतत् सूत्रम् अग्रिमं च अत्र यत् सूत्रं पठितम् इति एकसूत्रत्वेन एव दृश्यते। तस्य कः अभिप्रायः यत् अष्टाध्याय्याः मूले उयः इत्येव इति एकमेव सूत्रं पठितं वर्तते। तत्र नव्यपुस्तकेषु अथवा नूतनपुस्तकेषु किमर्थम् एतत् सूत्रद्वयं दृश्यते? उयः इति एकं सूत्रम् इति च अपरं सूत्रम्। तद्विषये अस्माकं परिज्ञानम् अग्रिमसूत्रद्वयम् उयः इति एकम् इति च अपरं पठित्वा भविष्यति। भवतु तत्र प्रथमम् उयः इति सूत्रं पठ्यते। उयः इति सूत्रे एकमेव पदं वर्तते। तच्च षष्ठीविभक्तेः एकवचनान्तं वर्तते। तत्र मूलशब्दः भवति उञ इति ञकारान्तः। तत्र च विद्यमानः ञ इति इत् संज्ञकः वर्तते, अर्थात् अनुबन्धः वर्तते इति। अस्य उ इत्येव अवशिष्यते इत्यर्थः। तत्रुच्यते व्याख्यात्रा एकपदं सूत्रम्, अर्थात् अस्मिन् सूत्रे एकमेव पदं वर्तते। कथयति? शाकल्यस्य इतौ नाम सम्बुद्धौ शाकल्यस्येतावनार्ष इत्यस्मात् सूत्रात् शाकल्यस्य इति पदम् इतौ इति च पदम् अनुवर्तते। ततः ईदूदे द्विवचनं प्रगृह्यम् इत्यस्मात् सूत्रात् प्रगृह्यम् इति च अनुवर्तते। सम्यक्। तत्र उच्यते उ इति ञित् उकारः निपातः। नाम प्रकृते उञ इति यः पठितः वर्तते सः ञित् अस्ति, तस्य उ इत्येव अवशिष्यते। यः उ इति अवशिष्यते सः ञित् अस्ति। ञ इत यस्य सः ञित्। अयं कश्चन निपातः वर्तते। कथयति अग्रे? तस्य इति शब्दे परे नाम अयं यः उ वर्तते तस्मात् यदा इति शब्दः परतः भवति तदा शाकल्यमते प्रगृह्यसंज्ञा स्यात् इति। शाकल्यस्य ऋषेः मते तदाह किमाह उञ इतौ वा प्रागुक्तम् इति मूले सूत्रार्थं पश्यन्तु। उञः इतौ वा प्रागुक्तम् नाम उञ इति यः एकाच् निपातः वर्तते उ इति, तस्मात् परतः यदि इति अवैदिकः अनार्षः वा शब्दः भवति परतः, तदा अस्य विकल्पेन प्रगृह्यसंज्ञा भवति इत्यर्थः। समीचीनं। कथयति? पूर्वोक्तं प्रगृह्यत्वम् इत्यर्थः। नाम मूले यदुक्तं प्रागुक्तम् इत्यस्य कः अर्थः? नाम प्राक्तनसूत्रे यत् प्रगृह्यत्वम् उक्तं तत् अस्य भवति इति। कस्य? उञ इति निपातस्य इति। कदा? अनार्षः इति शब्दः यदा परतः भवति तदा। उदाह्रियते उ इति विधि। मूले पश्यन्तु उ इति। अस्य च अर्थः पूर्वम् उक्तः एव। विस्मयादयः अन्ये अर्थाः बहवः अर्थाः भवितुम् अर्हन्ति। एवं खलु? अतः अवैदिकः इति शब्दः यदा परतः भवति
तदा प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञापक्षे प्रकृतिभावः अपि भवति। अतः उ इति प्रगृह्यसंज्ञापक्षे यणसन्धिः न प्रवर्तते इति शाकल्यस्य मते। अन्येषां मते तु इदं न भवति इति कृत्वा तत्र यणसन्धिः भवति। उ इति इत्यवस्थायाम् उ इत्यस्य स्थाने व इति आदेशः केन इको यणजि इत्यनेन मध्वरिः इत्यादिषु यथा तथा। अतः व इति मेलनेन विति इति रूपं सिद्धं भवति, रूपद्वयं सिद्धं भवति। उ इति विति इति च। सम्यक् व्याख्याता कथयति, निपात एकाजनाङ् इति नित्यं प्राप्ते विकल्पोऽयं नाम अयं विकल्पः भवति। सम्यक् तेन यतः एकाच निपातः अस्ति एषः कः उञ् इति, अतः तेन नित्यतया प्राप्यते स्म। परन्तु एतेन इति शब्दे परतः विकल्पः सिद्धः। सम्यक् अग्रे कथयति, प्रगृह्यत्वपक्षे प्रकृतिभावे प्रथमं रूपं नाम यस्मिन् पक्षे प्रगृह्यसंज्ञा भवति तस्मिन् पक्षे प्रथमं रूपम् उ इति इत्यर्थः। अग्रे कथयति, तदभावपक्षे यणादेशे द्वितीयं रूपं नाम प्रगृह्यसंज्ञा यस्मिन् पक्षे न भवति तत्र यणादेशः भवति, यणादेशे च सति द्वितीयं रूपं तत्र भवति इत्यर्थः। सम्यक् ततः अग्रिमं सूत्रं भवति, तत्र तस्य सूत्रस्य पदपरिचयः द्रष्टव्यः। उ इत्यत्र एकमेव पदं भवति, तच्च लुप्तविभक्तिकं भवति नाम प्रथमान्तं तद्, परन्तु प्रथमायाः श्रवणं न भवति। कुतः? सुपां सुलुक् इत्यादि वेदे यथा व्यवस्था तद्वद् वेदाङ्गेषु व्याकरणेषु अपि ऋषिणा तद्व्यवस्थायाः व्यवहृतत्वात्। सम्यक् नाम तादृशी व्यवस्था विभक्तिलोपव्यवस्था अत्रापि भवति। न च अयं नूतनः विषयः अस्माकं कृते अ इति सूत्रादारभ्य शृण्वन्तः स्मः। भवतु कथयति, इदमप्येकपदं सूत्रम्, अस्मिन् सूत्रे अपि एकमेव पदं वर्तते। कथयति अग्रे, ऊ इति दीर्घस्य अनुनासिकस्य ऊकारस्य लुप्तप्रथमा विभक्तिकस्य निर्देशः उक्तः एव मया एषः विषयः। नाम अत्र प्रथमा विभक्तिः लुप्ता वर्तते इति। नाम ऊ इति शब्दः वर्तते, तस्य अनुनासिकस्य लुप्तप्रथमाकम् इदं पदं भवति। नाम प्रथमा अत्र लुप्ता वर्तते। कुतः? लोपचिन्तनम् अर्थात् अपदन्न प्रयुञ्जीत इति ऋषेः उपदेशः। भाष्यकारः कथयति, अपदस्य प्रयोगः न कर्तव्यः। वैयाकरणानां जगति अथवा वैयाकरणानां नये पदं नाम सुबन्तं तिङन्तं च। नैयायिकानां यद्यपि शक्तं पदं, यत्र शक्तिः अर्थस्फोरणस्य काचित् शक्तिः, कश्चन शक्तिविशेषः वर्तते, तत्पदं तत् सुबन्तं भवतु असुबन्तं भवतु तिङन्तं भवतु अतिङन्तं भवतु यत्किमपि वा भवतु, तेषां मते पदस्य परिभाषा किञ्चित् भिन्ना। अस्माकं मते तु सुबन्तं तिङन्तं पदं भवति। भोः, अपदस्य च प्रयोगः न कर्तव्यः इति वैयाकरणानां दृढः कश्चन सिद्धान्तः। सम्यक् आम्, तर्हि अग्रे उच्यते। आम्, तर्हि अत्र ऊ इत्यत्रापि सुप् न श्रूयते इति चेत् प्रत्ययलक्षणत्वेन तद् आश्रीयते।
प्रत्ययलक्षणविषये किञ्चित् श्रुतमस्ति, बहु किमपि च अग्रे श्रोष्यते। विशेषेण शब्दाधिकारप्रकरणे श्रोष्यते। अग्रे कथयति ऊयः इत्यनुवर्तते, अर्थात् ऊ इति सूत्रं प्रति ऊयः इत्यस्य अनुवर्तनं भवति इत्यर्थः। अग्रे कथयति इतौ शाकल्यस्य प्रगृह्यम् इति च, अर्थात् समुद्धौ शाकल्यस्य तावनाश्रयत्यतः इतौ शाकल्यस्य इति द्वयं, प्रगृह्यम् इति तु ईदुदे द्विवचनं प्रगृह्यम् इत्यतः अनुवर्तते। गतसूत्रम् ऊयः इत्यपि अनुवृत्तम्। तदाह ऊय इतौ इत्यादिना। मूले सूत्रार्थं पश्यन्तु। अस्य कथयति ऊयः अर्थात् ऊयः स्थाने, इतौ अर्थात् इति शब्दे परतः दीर्घः अनुनासिकः, नाम दीर्घः अनुनासिकादेशः भवति। कः? इत्याख्यः। तस्य च का संज्ञा भवति? प्रगृह्यसंज्ञा। तदेव सूत्रार्थकरणवेलायां कथयन् अस्ति। दीर्घः अनुनासिकः प्रगृह्यश्च कः? इति अयम् आदेशः वा स्यात्, विकल्पेन स्यात् इति। सम्यक्। तेन तत्र अग्रे उदाहरणं सिद्धं भवति। किं तद्द्रष्टव्यम्? इति मूले पश्यन्तु। कथयति उक्तविधे ऊकारादेशे रूपम्। नाम उक्तविधः यः उञ् अस्ति, नाम यः उञ् अस्ति तस्य स्थाने ऊकारादेशे सति उक्तविधः कः? उञ् इति उक्तः खलु गतसूत्रे, तस्य स्थाने ऊकारादेशे रूपम्, अर्थात् ऊ इति अनुनासिकः आदेशः भवति। अतः स च प्रगृह्यः इत्यपि उक्तं खलु सूत्रार्थकरणसमये। प्रगृह्यश्च अपि च विकल्पेन। अतः ऊ इति रूपं सिद्ध्यति। सम्यक्। अग्रे उच्यते प्रगृह्यत्वात् प्रकृतिभावः। प्रगृह्यसंज्ञा अस्ति इति कृत्वा प्रकृतिभावो भवति। अतः ऊ इति इत्यत्र यण् न भवति, ऊ इति एवमेव तिष्ठति इत्यर्थः। सम्यक्। अग्रे कथयति एतदादेशाभावपक्षे, नाम अयमादेशः यस्मिन् पक्षे न भवति तस्मिन् पक्षे पूर्वसूत्रेण प्रगृह्यत्वे सति उ इति रूपम्। एवं खलु? नाम प्राक्तनसूत्रेण यस्मिन् पक्षे अयम् आदेशो न भवति तत्र किं रूपम्? उ इति। सम्यक्। प्रगृह्यसंज्ञायां रूपद्वयं सिद्धम्। कथयति प्रगृह्यत्वस्य अपि अभावे सति, नाम प्रगृह्यसंज्ञा यस्मिन् पक्षे नास्ति, यणादेशे विधि, यत् पूर्वमपि पठितं विधि इति रूपत्रयम् इति रूपमिति त्रीणि रूपाणि फलितानि। आहत्य सूत्रद्वयेन त्रीणि रूपाणि अस्माकं सविधे लब्धानि भवन्ति। इति, उ इति, विति इति च। सम्यक्। कथयति अग्रे तदेवम् उञः इति एकमेव सूत्रं विभज्य व्याख्यातं। पश्यन्तु, साक्षात् उक्तं। नाम इदम् एकमेव सूत्रं वर्तते। क्व? सूत्रकारेण एकसूत्रत्वेनैव अस्य पाठः कृतः वर्तते, परन्तु रूपत्रयं प्राप्नोतु तदर्थम् एतत् सूत्रं विभज्य उक्तं, नाम सूत्रद्वयम् अस्य अत्र कृतं। तर्हि तत्र आशङ्क्यते किं यदि एकमेव सूत्रं भवति उञः इति,
तर्हि एकेनैव सूत्रेण त्रीणि रूपाणि किं न प्राप्येरन् वा इति जिज्ञासा जायते। इचेत् न प्राप्यन्ते। कथं न प्राप्यन्ते तद् अग्रे व्याख्याता स्पष्टीकुर्वन्नस्ति। किं कथयति पश्यन्तु। एकसूत्रत्वे तु अर्थात् ऊयः ऊँ इत्येव यदि एकमेव सूत्रं रच्यते तर्हि तु क्रियते, यद्यपि कृतमेव अस्ति सूत्रकारेण, परन्तु सूत्रकारस्य काचित् न्यूनता अत्र उच्यमाना वर्तते। न्यूनता नाम अस्माभिः न च दीक्षितादिभिः। सूत्रकारस्य न्यूनता पूर्णस्य अधिकारः केवलः तत्समस्य ऋषेरेव, नान्यस्य। स च कः? पतञ्जलिः। तेन एषा युक्तिः बोधिता अस्ति। अतः एतैः उत्तरवर्तिभिः व्याख्यातृभिः तथा क्रियते, उच्यते च, प्रतिपाद्यते च। अन्यथा ऋषेः उल्लङ्घनं कर्तुं न कस्यापि धैर्यं भवतु। कुतः? ऋषिः प्रामाणिकः अतः। अस्तु, तर्हि किं कथयति? तदेवम् ऊयः ऊ इत्येकमेव सूत्रं विभज्य व्याख्यातम् अग्रे कथयति। एकसूत्रत्वे तु, नाम ऊयः ऊ इत्येव सूत्रमस्ति यदि, कथयति कः अर्थः स्यात् इति आदौ कथयति। यदि एकमेव सूत्रं तर्हि एवम् अर्थः स्यात्। कथम्? ऊयः इतौ परे ऊ इति अयं दीर्घः अनुनासिकः प्रगृह्यश्च आदेशः शाकल्यमते स्यात्। सम्यक् इति अर्थः लब्धः स्यात्। तदभावपक्षे, नाम शाकल्यमतं यत्र नास्ति तदभावपक्षे तु निपात एकाजनाङ् इति नित्यं प्रगृह्यत्वम् इति एतावत् लभ्येत। नाम रूपद्वयमेव लप्स्यते। ऊ इति उ इति। यदि एकमेव सूत्रं कुर्मः, शाकल्यमते ऊ इति आदेशः भवति स्म, निपात एकाजनाङ् इत्यनेन नित्यतया प्रकृतिभावः भवति स्म पक्षे, यत्र ऊ इति आदेशः न भवति स्म तस्मिन् पक्षे। तथा चेत् तृतीयाय रूपाय क्व अवसरः? अवसरः एव न लभ्यते स्म विति इत्यस्मै रूपाय। अतः तत्र कथयति ततश्च ऊ इति उ इति रूपद्वयमेव स्यात्, विति इति रूपं न लभ्येत, अतो विभज्य व्याख्यातम्। अतः एतत् विभज्य, नाम विभागं कृत्वा व्याख्यातं, योगविभागं कृत्वा अस्य अत्र व्याख्यानं कृतम् अतः एव इत्युच्यते। सम्यक्। नाम अत्र सूत्रे भाष्ये योगविभागः कृतः अस्ति। योगः नाम सूत्रं, विभागः नाम तस्य पृथक्करणम् इति पूर्वम् उपसर्गादृधातु इत्यादि सूत्रपठनवेलायाम् अस्माभिः पठितमेव वर्तते। तदुत्तरमपि चर्चा योगविभागविषये जाता आसीत्। भाष्ये एतद्रूपत्रयस्य इष्टसिद्ध्यर्थत्वात् योगविभागेन तत्र त्रीणि रूपाणि साधितानि वर्तन्ते। एतैः तत्र नव्यैः योगविभागपक्षमादाय एतत् सूत्रं विभज्य एव पठ्यते। प्राचीनेषु अष्टाध्याय्याः ग्रन्थेषु इदम् एकसूत्रत्वेन एव दृश्यते, एकसूत्रत्वेन अस्य पाठः भवति। यद्यपि अत्र विवादः अपि अस्ति। अत्र सूत्रद्वयमेव सम्मतं, मूलतः एव सूत्रद्वयमस्ति इति कथयन्ति। परन्तु भाष्यस्थं यदि पाठम् अथवा भाष्यम् अत्रत्यं पठन्ति यदि, तदा विषयः स्पष्टः भवति यत् प्रकृते एकमेव सूत्रं वा सूत्रद्वयं वा इति। अतः भवतु अस्माभिः तु रूपत्रयं साधनीयं, यच्च एकसूत्रस्वीकारेण ततः तस्य योगविभागपूर्वकम् आश्रीयते, अथवा सूत्रद्वयस्वीकारेण अपि यत्
रूपद्वयम् अस्माकं सविधे प्राप्तं रूपत्रयं यदस्माकं सविधे प्राप्तं भवत्येव। अधिकपरिज्ञानाय तु महाभाष्यम् उद्घाट्य अत्र द्रष्टव्यं। सद्यः व्याख्यातुः अनुसारं मूलस्य च अनुसारं यावती स्पष्टता अपेक्षिता तावती तु अस्माभिः तत्र प्राप्तैव। समीचीनम् इति कश्चन विशेषः एतत् सूत्रगतः अत्र सम्पन्नतां गतः इति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमसूत्रं तत्र त्रिपादितः भवति। त्रिपाद्यामपि तत्र अष्टमाध्यायः वर्तते। तृतीयः पादः वर्तते। तस्य च त्रयस्त्रिंशम् इदं सूत्रं भवति। सूत्रं भवति मय उञो वो वा। जिज्ञासा स्यात् भवतां किमर्थं प्रथमाध्यायात् साक्षात् अष्टमाध्यायं प्रविष्टवान् ग्रन्थकारः इति चेत् प्रसङ्गवशात्। प्रसङ्गः प्रचलति उञः। उञः सम्बन्धे विशिष्टा काचित् व्यवस्था तत्र त्रिपाद्याम् उक्ता वर्तते। तृतीयपादे सा पठ्यते। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं भवति मयः। तत्र मय इति शब्दः पञ्चमी विभक्तिः एकवचनं च भवति। ततः द्वितीयं पदं भवति उञः। उञः इत्यत्र षष्ठी विभक्तिः एकवचनं च भवति। तृतीयं पदं भवति वः। वः इत्यत्र प्रथमाविभक्तेः एकवचनं भवति। अत्र अकारः उच्चारणार्थः इति स्मर्तव्यं। नाम तृतीयं पदं यत् श्रूयते किल वः इति, तत्र व इति व्यञ्जनमात्रं विवक्षितम्। उच्चारणसौकर्याय अकारः पठितः। वस्तुतः सः अकारः तत्र नास्ति, सः उच्चारणार्थ एव। चतुर्थं पदं भवति वा। तत्पदं तु अव्ययपदं भवति, विभाषार्थे उपयुज्यते। न वेति विभाषा, न वा इति विभाषा इति पूर्वम् अस्माभिः पठितमेव अस्ति। सम्यक्। इतः साक्षात् प्राक्तनं सूत्रं भवति। तत्रैव अष्टाध्याय्यां भवन्तः पश्यन्तः स्युरेव। गमो ह्रस्वादजिगमननित्यम् इत्यतः अचि इति पदम् अनुवर्तते। व्याख्यातारं पश्यन्तु, सः सर्वं कथयन्नस्ति एतदपि। सः अपि कथयन्नस्ति एतत् सर्वं। किं कथयति? मयः इति पञ्चमी, उञः इति षष्ठी। उञः इत्यत्र षष्ठी विभक्तिः वर्तते। उञ इति शब्दस्य एकवचनं च तत्र भवति। अग्रे उक्तवान् गमो ह्रस्वादजिगमननित्यम् इत्यतः अचि इति अनुवर्तते। अपि च संहितायाम् इत्यपि तत्र अनुवर्तते एव। नाम संहिताधिकारस्थः अयं विषयः इत्यर्थः। सम्यक् इति पदच्छेदः, पदपरिचयः, अनुवृत्त्यादिविचारः सम्पन्नः। अधुना सूत्रार्थः द्रष्टव्यः। तत्र कथयति तदाह। किमाह तत् पश्यन्तु। मयः परस्य इत्यादिना सूत्रार्थं पश्यन्तु। मयः परस्य नाम मये तत्र मम टीकायां मयः इति जातं वर्तते। तत्र यकारं कुर्वन्तु। मयः परस्य तत् शोधनीयं। मय इति प्रत्याहारः न, मय इति प्रत्याहारः। मयः परस्य नाम मयि प्रत्याहारे यः वर्णः तस्मात् परस्य, तस्मात् परतः यदि ऊञ भवति, ऊञ अर्थात् ऊञ इति निपातः, उ इति रूपेण यः अवशिष्टः भवति, तस्य विकल्पेन
वः वा स्यात् अर्थात् व इति आदेशः भवति विकल्पेन भवति इत्युच्यते। समीचीनम्। अत्र सन्ति अग्रे विशेषाः, ते विशेषाः सर्वेपि अग्रिमपाठे अस्माभिः पठिष्यन्ते। अद्य तावत् एतावन्तमेव विषयं पठित्वा एतं पाठम् अत्रैव उपसंहरामः। मङ्गलं भवति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। एवञ्च अच्सन्धिप्रकरणस्यास्य पञ्चषष्ठः पाठः अथवा पञ्चषष्टितमः पाठः सम्पन्नतां गतः।